नित्रयं नमस्कृत्य दुक्ति परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। गतपाठे स्त्रीप्रत्ययप्रकरणं समापितम्। केवलं एतावता स्त्रीप्रत्ययप्रकरणे किमुक्तं तस्य संग्रहः मया उल्लिखितः अस्ति। प्रधान प्रत्ययः केभ्यः कः स्त्रीप्रत्ययः भवति इति अत्र उल्लिखितं। सर्वाणि सूत्राणि अत्र न सन्ति, किन्तु पाठितेषु प्रधानानि सूत्राणि अत्र वर्तन्ते। अतः तदेकवारं परिशीलयामः। किञ्च ततः परं कोऽपि प्रश्नः अस्ति चेत् तस्य उत्तरं वक्तुं शक्नोमि। तावता इदं प्रकरणं समाप्यते। तत्र स्त्रीप्रत्ययाः प्रातिपदिकात् भवन्ति इति जानीमः। प्रातिपदिकम् अजन्तं भवति उत हलन्तं भवति। अजन्तेष्वपि अकारान्तं निकारान्तं उकारान्तम् इत्येवं क्रमेण प्रातिपदिकानि भवन्ति। अतः तेन क्रमेण एव स्त्रीप्रत्ययाः अपि उक्ताः वर्तन्ते। तत्र आधिक्येन सूत्राणि, बहूनि सूत्राणि अदन्तप्रातिपदिकम् आश्रित्य उक्तानि। तत्र तेन क्रमेण एव लिखितम्। अजन्तः, अजन्तेषु अदन्तप्रातिपदिकम्, अदन्तप्रातिपदिकसम्बद्धानि सूत्राणि बहूनि वर्तन्ते। अत्र प्रत्ययस्थाककारात् पूर्वस्य अकारस्य इकारः इति लिखितमस्ति। एवञ्च अदन्तप्रातिपदिकात् उत्सर्गतः अर्थात् सामान्यतः टाप् इति स्त्रीप्रत्ययः उक्तः। इदं सामान्यं, तस्य विशेषाः अर्थात् अपवादाः वर्तन्ते। सामान्यतया उत्सर्गतः ह्रस्वाकारान्तं प्रातिपदिकं चेत् तदा टाप् प्रत्ययः भवति। यदा टाप् प्रत्ययः भवति तदा उदाहरणं स्वीकुर्मः। अत्र गता इति उदाहरणं दत्तम्। अत्र गत इति गमधातोः त प्रत्ययान्तं रूपम्। गत तस्मात् टाप् प्रत्यये केवलम् आकारः अवशिष्यते। अकारस्यापि इत्संज्ञा, पकारस्यापि इत्संज्ञा, किन्तु इत्संज्ञया प्रक्रियायां कोऽपि परिणामः न भवति। अर्थात् टकाराश्रितं कार्यं प्रक्रियाकाले किमपि नास्ति, पकाराश्रितं कार्यमपि अत्र नास्ति। एवञ्च गत आ ततः परं सवर्णदीर्घसन्धौ गता इति रूपम्। अस्तु, गत आ गता। एवं अकारान्तात् टाप् प्रत्ययः भवति। किन्तु यदि अन्ते ककारः वर्तते, सः ककारः यदि प्रत्ययस्य, तर्हि अकारस्य स्थाने इकारादेशः अपि भवति। टाप् प्रत्ययेन सह इकारादेशः अपि भवति। उदाहरणार्थं पाचकशब्दः, तस्मात् टाप् प्रत्ययः, तत्र केवलम् आकारः अवशिष्यते। अत्र अयं शब्दः ककारान्तः, अयं ककारः प्रत्ययस्य अर्थात् कृत् प्रत्यये, अत्र अक इति पच इति धातुः, अक इति कृत् प्रत्ययस्य भागः। एवञ्च प्रत्ययस्य ककारः इति कारणेन पूर्वं विद्यमानस्य अकारात् प्राक् विद्यमानस्य अकारस्य स्थाने इकारादेशः अपि भवति। अतः पाचक इति वर्तते, इकारादेशे पाचि, अत्र स्त्रीप्रत्यये योजिते पाचिका इति रूपम्। अस्तु, एवञ्च ह्रस्वाकारान्तः शब्दश्चेत् तदा टाप् इति उत्सर्गः प्रत्ययः। तत्र यदि ककारान्तं प्रातिपदिकं, तर्हि यदि सः ककारः प्रत्ययस्य, तदा पूर्वं विद्यमानस्य अकारस्य इकारादेशः भवति। इदं स्त्रीप्रत्ययाश्रितं कार्यम्।
ततः तत्र बहवः विशेषाः वर्तन्ते। अकारान्तात् ह्रस्वाकारान्तात् टाप् इति उक्तम्, किन्तु अन्येपि प्रत्ययाः अपवादत्वेन अन्येपि प्रत्ययाः उक्ताः। अत्र तस्मिन्नेव सूत्रे अजादितः टाप् इत्यनेन टाप् प्रत्ययः विधीयते। तस्मिन्नेव सूत्रे अंशद्वयमस्ति। एकं तु अतः अर्थात् ह्रस्वाकारान्तात् टाप् भवति इति उत्सर्गः। अजादिगणः अपि पठितः। अजादिगणे विद्यमानाः ये शब्दाः तेभ्यः अपि टाप् भवति इति। अयं गणः किमर्थम् उक्तः इति चेत् अग्रे टाप् प्रत्ययस्य अपवादाः वर्तन्ते। अत्रैव अस्ति, अग्रे विद्यमानाः सर्वेपि अपवादाः अत्र पश्यन्ति ज्ञायते। ङीप् ङीष् इत्येवम् अन्ये प्रत्ययाः ह्रस्वाकारान्तात् विहिताः वर्तन्ते। अतः अत्र अजादिगणे ये शब्दाः पठिताः तेभ्यः अन्ये प्रत्ययाः प्राप्ताः, अर्थात् ङीप् वा ङीष् वा प्राप्तः वर्तते। तस्य बाधनार्थम् अजादिगणे केचन शब्दाः पठिताः सन्ति। तस्मिन् गणे ये पठिताः तेभ्यः टाप् प्रत्ययः एव भवति। अग्रिमैः सूत्रैः यः अन्यः प्रत्ययः प्राप्तः तद्बाधनार्थम् अजादिगणे केचन शब्दाः पठिताः। उदाहरणार्थम् अजाशब्दः, तस्य अग्रे एव सूत्रमस्ति। इदम् अजा इति जातिवाचकं पदं वर्तते। जातिवाचकं पदं चेत् तत्र ङीष् प्रत्ययः प्राप्तः। तद्बाधनार्थम् अजशब्दः गणे पठितः अस्ति। एवम् एते सर्वेपि अजा एडका अश्व सर्वेपि सर्वेषां ङीष् प्रत्ययः प्राप्तः। एवं केषाञ्चित् ङी प्रत्ययः अपि प्राप्तः अस्ति। अतः अजादिगणः यः वर्तते सः टापः अपवादत्वेन यानि सूत्राणि वर्तन्ते तद्बाधनार्थम् अयं गणः निर्मितः। अत्र टाप् एव भवति इति। एवञ्च अज शब्दः टापि कृते सवर्णदीर्घः अजा, एवम् एडका अश्व इत्यादि। ततः एवञ्च इदम् उत्सर्गः इत्युक्तं, ह्रस्वाकारान्तात् टाप् भवति इति। अजादिगणः वर्तते, सः तु अपवादस्य अपवादत्वेन इदं व्याकरणे प्रतिप्रसवः इति कथ्यते। प्रसूतस्य पुनः प्रसूतिः, ह्रस्वाकारान्तात् टाप् भवति इति उक्तं, तस्य बाधनम् अन्यैः कृतं, तस्य बाधनार्थं पुनः अजादिगणः निर्मितः। अस्तु, अग्रे तत्र प्रथमवयोवाचकात् शब्दात् ङीप् भवति। वयसि प्रथमे इति सूत्रमस्ति। प्रथमवयोवाचकात् इत्यनेन चरमवयः विहाय, अर्थात् वृद्धा वृद्धशब्दः, इदं तु चरमवयोवाचकम्, अन्तिमवयः, तादृशशब्दान् विहाय अन्ये ये शब्दाः वयोवाचकाः तेभ्यः ङीप् प्रत्ययः भवति। उदाहरणार्थं कुमार इति वयोवाचकशब्दः ह्रस्वाकारान्तः, इदं सर्वम् अदन्तस्य विषये, अदन्तः वयोवाचकशब्दः, अतः ङीप् प्रत्ययः भवति। अत्र अकारान्तः इति कारणेन टाप् प्रत्ययः प्राप्तः। टापं बाधित्वा अनेन सूत्रेण ङीप् प्रत्ययः विधीयते। अतः कुमारी इति रूपं। किन्तु वृद्धा अत्र ङीप् न भवति। किमर्थम्? इदं तु अन्तिमवयोवाचकं पदमस्ति, तत्र टाप् एव। एतस्य बाधनार्थं केचन शब्दाः अजादिगणे पठिताः। उदाहरणार्थं बाला, बाला शब्दः अत्र ङीप् नास्ति। किमर्थं नास्ति? अयम् अजादिगणे पठितः वर्तते। एवं वत्सा, अत्रापि ङीप् नास्ति, अजादिगणे अयं पठितः। एवं कन्या इत्यत्रापि नास्ति, पाणिनिना एव साक्षात् कन्या इति पदं निर्दिष्टं, कन्यायाः इति पदप्रयोगः कृतः, अतः ङीप् नास्ति। एवं केषाञ्चित् ङीप् नास्ति, अतः किन्तु वयोवाचकशब्दश्चेत् ङीप् भवति इति इदानीम् उत्सर्गः जातः। टाप् अकारान्तात् टाप्, तद् बाधित्वा वयोवाचकः अचरमवयोवाचकः शब्दः चेत् ङीप् इत्युक्तं, तस्य बाधनमपि
अजादिगणे केचन शब्दाः पठिताः तेन तस्य वाचनमपि भवति। अस्तु। अग्रे द्विगुसमासान्तः शब्दश्चेत् अकारान्तः द्विगुसमासः वर्तते तदा अपि ङी प्रत्ययः भवति। उदाहरणार्थम् अत्र अस्ति, अत्र प्रक्रियायां दर्शयामि। कुमार शब्दात् ङी प्रत्ययश्चेत् कुमार ङी प्रत्यये ङकारस्य इत्संज्ञा पकारस्य इत्संज्ञा अतः इ इति अवशिष्यते। कुमार इ। इदानीं ङी प्रत्यये परे अकारस्य लोपः भवति, अन्त्यस्य अकारस्य लोपः। ईकारे परे अकारस्य लोपः यस्येति च इति सूत्रं वर्तते। अतः कुमार इ संहितायां कुमारी इति रूपम्। अस्तु। एवं सर्वत्रापि ङीप् ङीष् ङीन् सर्वेषु प्रत्ययेषु एवमेव प्रक्रिया। तत्र अकारस्य यदि अकारान्तः शब्दस्य तकारस्य लोपः भवति यस्येति च। ईकारे तद्धिते च परे भस्य इवर्ण अवर्णयोः लोपः। इवर्णस्यापि लोपः विधीयते, अत्र सर्वत्र अवर्णस्य लोपः। अस्तु। इदानीं द्विगुसमासस्य विषये त्रयाणां लोकानां समाहारः। त्रिलोक अयम् अकारान्तः शब्दः वर्तते। अकारान्तत्वात् टाप् प्रत्यये प्राप्ते तं बाधित्वा द्विगुसमासः अकारान्त द्विगुसमासः इत्यतः द्विगोः इति सूत्रेण अत्र ङी प्रत्ययः भवति। एवञ्च त्रिलोकी इति रूपम्। एवमेव त्रिपादी त्रिपादी असिद्ध त्रयाणां पादानां समाहारः त्रिपादी। पादशब्दः अकारान्तः, अतः टाप् प्रत्यये प्राप्ते बाधित्वा द्विगुसमासः इति कारणेन ङीप्। किन्तु त्रिफला शब्दः वर्तते, त्रिफलाचूर्णम्। त्रिफला शब्दः आकारान्तः अस्ति, त्रयाणां फलानां समाहारः त्रिफली इति भवेत्। किन्तु किमर्थं तत्र ङीप् नास्ति इति चेत् त्रिफला शब्दः अजादिगणे पठितः। एवं येषां तत्र बाधनमिष्टं ते सर्वेपि अजादिगणे पठिताः वर्तन्ते। अग्रे यानि सूत्राणि सन्ति तेषां बाधनमिष्टं चेत् तादृशाः अजादिगणे वर्तन्ते। अतः त्रिफला शब्दः अजादिगणे पठितः इत्यतः अत्र ङीप् नास्ति, किन्तु टाप् एव। एवञ्च द्विगोः द्विगुसमासत्वात् ङीप्यः प्राप्तः तं बाधित्वा अजादिगणे पठितत्वात् टाप् एव भवति, अतः त्रिफला इति रूपम्। अस्तु। अग्रे बहुव्रीहि इदं तु समाससम्बद्धम् उच्यमानमस्ति। आदौ प्रथमवयोवाचकशब्दस्य विषये उक्तं, द्विगुसमासस्य विषये उक्तम्। इदानीं बहुव्रीहिसमासस्य विषये। बहुव्रीहिसमासः चेत् तत्र सर्वत्र नास्ति, केवलं संख्यादिः हायनान्तः संख्यावाचकशब्दः आदौ भवेत्, हायनशब्दः अन्ते भवेत्, तदा ङीप् प्रत्ययः भवति। इदं वयोवाचकं पदं। द्विहायनी द्विहायनी बाला, यस्याः वर्षद्वयम् अतीतं सा बाला द्विहायनी। एवं त्रिहायणी। अत्र हायनान्तः बहुव्रीहिसमासः चेत् संख्यादिः भवेत्, हायनान्तः भवेत्, तादृशः चेदेव ङी प्रत्ययः। अत्रापि अकारान्तत्वात् टाप् प्राप्तः तं बाधित्वा ङी प्रत्ययः भवति। अग्रे बहुव्रीहिः अथवा अन्यपदार्थप्रधानः तत्पुरुषः। सामान्यतः तत्पुरुषः उत्तरपदार्थप्रधानो भवति, किन्तु कदाचित् अन्यपदार्थप्रधानः अपि तत्पुरुषः वर्तते। निष्कौशाम्बिः निर्गतः, कौशाम्बी इति कश्चन देशः, निर्गतः कौशाम्ब्याः निष्कौशाम्बिः कश्चन पुरुषः। यः कौशाम्बी देशात् निर्गतः सः निष्कौशाम्बिः। अयं बहुव्रीहिसमासो न, किन्तु अन्यपदार्थप्राधान्यम् अस्ति। एतादृश तत्पुरुषसमासोऽपि वर्तते।
अतः बहुव्रीहि समासः अथवा अन्यपदार्थप्रधानः तत्पुरुषसमासः। तत्र ङी प्रत्ययः ङीष् प्रत्ययः भवति। ङीष् प्रत्ययः कस्य इति चेत् स्वाङ्गान्तात् अङ्गं, स्वाङ्गम् इत्यस्य लक्षणं तत्र अस्माभिः पठितं कौमुद्याम्। एवञ्च स्वाङ्गान्तं भवेत्, स्वाङ्गवाचकं पदम् अन्ते भवेत्। असंयोगोपधात्, स्वाङ्गवाचकं नाम केशः, शिरः इत्यादि, इदं सर्वं स्वाङ्गवाचकं। किन्तु अकारान्तं भवेत्, ह्रस्वाकारान्तं स्वाङ्गवाचकं पदम्। उपधायां संयोगः न भवेत्, तादृशं यत् स्वाङ्गवाचकं पदमस्ति तस्मात् ङीष् प्रत्ययः भवति। कदा बहुव्रीहि समासः अथवा अन्यपदार्थप्रधानः तत्पुरुषसमासः। उदाहरणार्थं अत्र ङीष् विकल्पेन चेत् किं भवति, अकारान्तात् टाप् भवेत् उत्सर्गतः, अतः पक्षे टाप् प्रत्ययः एव। उदाहरणार्थम् अत्र केशमतिक्रान्त, अयं तत्पुरुषसमासः। केशं किन्तु अन्यपदार्थप्रधानः। केशम् अतिक्रान्तः, अतिकेशा अथवा अतिकेशी इति रूपम्। बहुव्रीहेः उदाहरणं चन्द्रमुखी, चन्द्रस्य मुखम् इव, मुखं यस्याः सा, अथवा चन्द्रः इव मुखं, चन्द्रः इव मुखं यस्याः सा चन्द्रमुखी। ङीष् विकल्पेन इत्यतः पक्षे टाप् चन्द्रमुखा। अस्तु। एवञ्च समासस्य विषये उक्तं। ततः परं प्रत्ययमाश्रित्यापि स्त्रीप्रत्ययः विहितः अस्ति। प्रत्ययो नाम प्राधान्येन कृत् प्रत्ययः, पुनः तद्धितप्रत्ययः। यतः कृदन्तं प्रातिपदिकं भवति, तद्धितान्तं प्रातिपदिकं भवति। एवञ्च प्रातिपदिकात् स्त्रीप्रत्ययः विधीयन्ते। प्रत्ययः कीदृशः कृतः अस्ति, कीदृशः कृत् प्रत्ययः कृतः अथवा कीदृशः तद्धितप्रत्ययः कृतः वर्तते इति आश्रित्य स्त्रीप्रत्ययाः प्रवर्तन्ते। तत्र केचन प्रत्ययाः सूत्रेण एव उक्ताः। टित् प्रत्ययः, उदाहरणार्थं ट इति प्रत्ययः वर्तते। एवम् अण् प्रत्ययः, अञ्, द्वयसच्, दघ्नञ्, दघ्नच् प्रत्ययः, मात्रच्, तयप्, ठक्, ठञ्, क्वरप्, यञ्, एते प्रत्ययाः अन्ते भवन्ति चेत् तत्र आधिक्येन एते तद्धितप्रत्ययाः। टित् कृत् प्रत्ययः भवति, अण्णपि कृत् प्रत्ययः भवति। एवम् एतत् प्रत्ययान्ताः शब्दाः अकारान्ताः, सर्वेपि एते अकारान्ताः एव भवन्ति, ह्रस्वाकारान्ताः भवन्ति। एते सर्वेपि ङीप् प्रत्ययं प्राप्नुवन्ति। अत्रापि अकारान्तत्वात् टाप् प्रत्ययः प्राप्तः, टापं बाधित्वा अनेन सूत्रेण ङीप् प्रत्ययः विधीयते, प्रत्ययम् आश्रित्य। उदाहरणार्थं कुरुचरि, अत्र चरेः टः इति टप् प्रत्ययः, चर धातोः ट प्रत्ययः, अयं कृत् प्रत्ययः वर्तते। एवञ्च टप् प्रत्ययान्तः इति कारणेन, अर्थात् टित् प्रत्ययः, टित् ट इत्यत्र टकारस्य इति संज्ञा, टः इत् यस्य सः टित्। टित् प्रत्ययान्तः इत्यतः टापं बाधित्वा अनेन सूत्रेण ङीप् प्रत्ययः भवति, अतः कुरुचरि। एवं द्वयसच् प्रत्ययः चेत् तदापि ङीपेव, ऊरुद्वयसि, ऊरु प्रमाणम् अस्य। एवं यादृशी, यादृश कञ् प्रत्ययः, यादृशी, तादृशी, कीदृशी सर्वत्रापि ङीप् भवति अकारान्तश्चेदपि। एवं सौपर्णेयी, सुपर्णायाः अपत्यं स्त्री सौपर्णेयी। अत्र ढ प्रत्ययः त्यक्तः मया, तदपि योजनीयं। सौपर्णेयी तत्र ढक् प्रत्ययः।
अस्तु एवञ्च प्रत्ययान् आश्रित्य केचन केचन तद्धितप्रत्ययाः केचन कृत् प्रत्ययाः तान् आश्रित्य अपि स्त्री प्रत्ययः विधीयते। एवञ्च प्रातिपदिकम् आश्रित्य इति उत्सर्गः अकारान्तं ह्रस्वाकारान्तं प्रातिपदिकं चेत् टाप् इति उत्सर्गः। ततः परं प्रथमवयोवाचक अर्थमाश्रित्य उक्तं प्रथमवयोवाचकं प्रातिपदिकं चेत् नीप् इत्युक्तं। समासमाश्रित्य द्विगुसमासं बहुव्रीहि समासं च आश्रित्य स्त्री प्रत्ययः विहितः नीप् पुनः ङीष् अनयोः विधानं कृतम्। इदानीं प्रातिपदिकं कीदृशं केन प्रत्ययेन सिद्धमिदं प्रातिपदिकम् इत्याश्रित्य स्त्री प्रत्ययः विहितः वर्तते। अग्रिमम् अपि तादृशमेव षित् षकारः इति षित् प्रत्ययान्तः चेदपि ङीष् प्रत्ययः तदा किं भवति ङीष् भवति। उदाहरणार्थं नर्तकशब्दः नर्तकशब्दः श्वुन् प्रत्ययान्तः नृत् इति धातुः श्वुन् प्रत्ययश्चेत् नर्तक इति रूपं भवति। श्वुन् प्रत्ययः षित् मूर्धन्यः षकारः इत् अतः षित्वात् अत्र ङीष् प्रत्ययः अतः नर्तकी इति रूपम्। एवं गौरादिः कश्चन गणः वर्तते अस्मिन् गणे ये पठिताः ते अपि ङीष् प्रत्ययमेव प्राप्नुवन्ति। उदाहरणार्थं गौरी दूती दूतः दूती एवं प्रत्ययमाश्रित्य पुनः गौरादिगणः वर्तते तदाश्रित्य ङीष् प्रत्ययः विहितः। अत्रापि टाप् प्राप्तः टापं बाधित्वा ङीष् भवति। अग्रे पुनः पुंयोगात् स्त्रियां विद्यमानं पदम् अर्थात तस्य स्त्री तस्य भार्या इति वक्तुं तस्मिन् अर्थे विद्यमानं पदं चेत् तदापि टाप् नास्ति ङीष् प्रत्ययः। उदाहरणार्थं गोपः यः गां पाति सः गोपः तस्य भार्या इति वक्तुं गोपस्य स्त्री पुंयोगात् तत्र गोपः कश्चन तत्सम्बन्धात् इदं पदं प्रयुज्यमानं वर्तते अतः पुंयोगात् प्रयुज्यमानं पदं तदा ङीष् प्रत्ययः भवति। अतः गोपी इति रूपं सा गां न पाति किन्तु गोपस्य भार्या इति कारणेन गोपी इति प्रयोगः। अतः पुंयोगात् स्त्रियां विद्यमानं पदं चेत् तदा ङीष् प्रत्ययः गोपस्य स्त्री गोपी। इन्द्रस्य स्त्री इन्द्राणी आचार्याणि आचार्यस्य स्त्री आचार्याणि या स्वयं पाठयति सा तो तस्मात् ह्रस्वाकार आचार्य शब्दः ह्रस्वाकारान्तः इति कारणेन टाप् एव भवति। या स्वयं पाठयति सा आचार्या आचार्यस्य स्त्री आचार्यस्य भार्या आचार्याणि। एवञ्च अयम् अपवादः टाप् प्रत्ययस्य अतः अस्मिन् अर्थे ङीष् इति उक्तं। यदि अयम् अर्थः नास्ति तर्हि टाप् एव अतः आचार्या इति रूपम्। अस्तु अग्रे इतोपि एकः विशेषः अस्ति जातिवाचकं पदं चेत् जातिलक्षणं कौमुद्याम् अस्माभिः दृष्टम्। आकृतिग्रहणा जातिः इति अत्र कारिका आसीत्। एवञ्च जातिलक्षणं वर्तते। जातिवाचकं पदं चेत् अयोपथाद् उपथायां यकारः न भवेत् तादृशं जातिवाचकं पदम्। यत् न स्त्रियां नियतं सर्वदा स्त्रीलिङ्गे विद्यमानं पदं न भवेत् अन्यस्मिन्नपि लिङ्गे तत् पदं भवेत् तादृशात् ङीष् प्रत्ययः भवति स्त्रीत्वे। उदाहरणार्थं व्याघ्री व्याघ्रजातिः अत्र अकारान्तत्वात् टापि प्राप्ते जातिवाचकं पदं यकारोपथं न व्याघ्ररेफः अस्ति पदायां यकारः नास्ति। स्त्रियां नियतं न पुल्लिङ्गे अपि वर्तते व्याघ्रः इति पुल्लिङ्गे अस्ति अतः अस्मात् स्त्रीत्वविवक्षायां ङीष् व्याघ्री एवं कुक्कुटी सूकरी एतादृशेषु ङीष् प्रत्ययः भवति। एतस्यैव अपवादः अस्माभिः पूर्वं दृष्टः अजा एडक
अजशब्दः अपि जातिवाचकः एव, किन्तु तत्र ङीष् न भवति। जातिवाचकश्चेदपि ङीषं बाधित्वा अजादिगणे पठितत्वात् टाप्। एवम् अश्वा अश्वी इति न भवति, जातिवाचकश्चेदपि ङीषं बाधित्वा टाप् प्रत्ययः। अस्तु। इत्येवम् अकारान्तः ह्रस्वाकारान्तं प्रातिपदिकं चेत् तदा टाप् इति उत्सर्गः, तस्य अपवादत्वेन केचन प्रत्ययाः उक्ताः। क्वचित् ङी प्रत्ययः उक्तः, क्वचित् ङीष् स्वरे भेदः, अन्यत् तत् रूपे कोऽपि भेदः नास्ति, ङीपि ङीषि च। तत्र प्रत्ययमाश्रित्य केचन प्रत्ययाः कृत्प्रत्ययं युद्धप्रत्ययमाश्रित्य समासमाश्रित्य अर्थमाश्रित्य तत्र स्त्रीप्रत्ययाः विहिताः वर्तन्ते। अस्तु। अग्रे इदम् अदन्तस्य विषये अस्माभिः दृष्टं। विशेषेण अदन्तशब्दानां विषये एव प्रत्ययाः उक्ताः। आधिक्येन सूत्राणि अदन्तप्रातिपदिकानि आश्रित्य एव वर्तन्ते। ततः परम् इदन्तप्रातिपदिकस्य विषये तत्र बहूनां विषये नास्ति। विशेषेण पतिशब्दस्य विषये सूत्राणि वर्तन्ते। पतिशब्दः इकारान्तः, पतिशब्दस्य नकारादेशः उक्तः स्त्रीत्वविवक्षायां यज्ञसंयोगे इत्युक्तम्। यदि नकारादेशः भवति तदा किं भवति? अत्र लिखामि। पतिशब्दः वर्तते, नकारादेशः चेत् सः कुत्र भवेत्? अन्त्यस्य वर्णस्य स्थाने भवेत्। अन्त्यः वर्णः कः? इकारः। तस्य स्थाने नकारादेशश्चेत् तदा पत्नु इति रूपम्। इदानीम् इदं नकारान्तं जातं। नकारान्तस्य प्रातिपदिकस्य ङी प्रत्ययः विहितः अस्ति, अतः पत्नु शब्दात् ङी प्रत्ययः भवति। ईकारः अवशिष्यते, पत्नी इति रूपं सिद्ध्यति। अस्तु। एवञ्च साक्षात् स्त्रीप्रत्ययः न उक्तः, नकार आदेशः उक्तः, नकारान्तत्वात् स्त्रीप्रत्ययः भवति ङीप्। एवमेव पूर्वपदम् अस्ति चेत् तदा विकल्पेन ङी प्रत्ययः, विकल्पेन ङीप् न, विकल्पेन नकारादेशः। नकारादेशपक्षे ङीप् भवति, नकारादेशः नास्ति चेत् ङीप् अपि नास्ति। विकल्पेन ङीप् इति नापेक्षितम्। नकारादेशः विकल्पेन भवति। उदाहरणार्थं गृहपतिः, गृहस्य पतिः, काचित् स्त्री इति अर्थः अपेक्षितः। तदा अयं सपूर्वः अर्थात् पतिशब्दात् पूर्वं किञ्चित् पदम् अस्ति, अतः सपूर्वः पूर्वेण सह विद्यमानः इत्यतः नकारादेशः विकल्पेन। नकारादेशः भवति चेत् गृहपत्नी, नकारादेशः भावे गृहपतिः। एवं राष्ट्रस्य पतिः, राष्ट्रपतिः, राष्ट्रपत्नी। यदि काचित् स्त्री इष्टा, विकल्पेन नकारादेशः। ततः तद्विषये एव अस्ति सपत्न्यादिषु नित्यं। सपत्न्यादिः कश्चन गणः, तस्मिन् गणे ये पठिताः तेभ्यः नित्यमेव, तेषां नित्यमेव नकारादेशः वर्तते। उदाहरणार्थं सपत्नी, समानः पतिः यस्याः सा सपत्नी। एकपत्नी वा जातम्, एकपत्नी। एवं वीरपत्नी, वीरः पतिः यस्याः सा वीरपत्नी। अत्र नित्यमेव नकारादेशः भवति। इदं सर्वं पतिशब्दमाश्रित्य वर्तते। ततः इकारान्तेषु अन्यदेकम् अस्ति मनुष्यजातिवाचकं चेत्। इदं जातिः इति अत्र अर्थः उक्तः अस्ति। यदि अपत्यप्रत्ययाः भवन्ति चेदपि सः जातिवाचकः एव भवति। उदाहरणं दाक्षी, दक्षस्य अपत्यं स्त्री इत्यर्थे अपत्यार्थकः प्रत्ययः अस्ति, अतः इदं जातिवाचकं पदम् इति स्वीक्रियते।
दक्षस्य अपत्यं स्त्री इत्यर्थे ङीष् प्रत्ययः भवति। अत्र दक्षस्य अपत्यम् इत्यर्थे दाक्षि इति पदं ह्रस्व इकारान्तं पदं पुल्लिङ्गे चेत् दाक्षिः इति रूपं भवति। एवञ्च इदन्तं प्रातिपदिकमस्ति, अतः अत्र योजितं। तत्र पुल्लिङ्गे दाक्षिः इति रूपम्, अकारान्तात् तस्य अपत्यम् इत्यर्थे इञ् इति कश्चन प्रत्ययः क्रियते, अतः दाक्षिः। अपत्यं स्त्री इत्यर्थे इदं जातिवाचकं पदम् इत्यतः अपत्यप्रत्ययान्तत्वात् अत्र ङीष् प्रत्ययः, अतः दाक्षी इति रूपम्। एवञ्च इदन्त प्रातिपदिकस्य विषये आधिक्येन किमपि नास्ति। मतिः गतिः इत्यादौ स्त्रीत्वमेव अस्ति, स्त्री प्रत्ययः कोऽपि नास्ति। अत्र रात्रिः कुत्रापि स्त्री प्रत्ययः न भवति। रात्रिशब्दात् विकल्पेन अस्ति इति क्वचित् उक्तमस्ति, रात्री इत्यपि वर्तते इति। अन्यथा अन्यत्र इकारान्तः शब्दः चेत् स्त्री प्रत्ययः कोऽपि नास्ति। केवलं प्रतिशब्दस्य विषये उक्तं, मनुष्यजातिवाचकः इकारान्तश्चेत् स्त्री प्रत्ययः उक्तः अस्ति। अस्तु, अग्रे ईदन्तं प्रातिपदिकं, तत्र स्त्री प्रत्ययः न उक्तः, ते स्त्रियामेव भवितुम् अर्हन्ति। ईदन्तं कला आधिक्येन किं भवति, तत् स्त्री प्रत्ययान्तमेव भवति, पुनः स्त्री प्रत्ययः न भवति। उदाहरणार्थं नदी, इदं स्त्री प्रत्ययान्तमेव, ईकारान्तं स्त्री प्रत्ययान्तमेव अस्ति। एवं गौरी स्त्री प्रत्ययान्तमेव अस्ति, गौर अकारान्तः आसीत्, तस्मात् स्त्री प्रत्ययः कृतः ईकारान्तं जातम्। लक्ष्मी शब्दः, लक्ष्मी शब्दः स्त्री प्रत्ययः एव न भवति, तत्तु उणादि प्रत्ययेन सिद्धः अस्ति, अतः सूत्र स्त्री प्रत्यय विधायकं सूत्रं किमपि नास्ति, अतः लक्ष्मी इति स्त्री प्रत्ययान्तमेव न। अस्तु, एवञ्च अकारान्तात् स्त्री प्रत्यये कृते ईकारान्तं प्रातिपदिकं लभ्यते। साक्षात् यत् ईकारान्तं लक्ष्मी इत्यादि, तस्मात् कोऽपि स्त्री प्रत्ययः न उक्तः। अतः एव लक्ष्मी शब्दात् प्रथमाविभक्ति एकवचने लक्ष्मीः इति रूपं भवति, स्त्री प्रत्ययान्तः नास्ति इति कारणेन। अन्यथा नदी इतिवत् सुप्रत्ययस्य लोपः भवेत्, किन्तु लक्ष्मीः तत्र विसर्गः अपि वर्तते, तस्य कारणं स्त्री प्रत्ययान्तो न सा शब्दः। अस्तु, इत्येवम् ईकारान्तस्य विषये विशेषः कोऽपि न उक्तः। उदन्तं प्रातिपदिकं, ह्रस्व उकारान्तं प्रातिपदिकं चेत् यदि गुणवाचकम् अस्ति तर्हि विकल्पेन ङीष् प्रत्ययः भवति। उदाहरणार्थं मृदुशब्दः गुणवाचकः, अतः विकल्पेन ङीष् प्रत्यये मृद्वी पक्षे मृदुः रूपद्वयम् अपि वर्तते। मृदुः इत्यपि स्त्रियां प्रयोक्तुं शक्यते, विकल्पेन स्त्री प्रत्ययः इति कारणेन मृद्वी इति तु प्रयोक्तुं शक्यते एव। एवं सेनानी शब्दः उक्तः हरिदास महोदयेन, सत्यं, सेनां नयति इति सेनानी, धातुः एव नी इति, अतः तत्र स्त्रियामपि स्त्री प्रत्ययः कोऽपि न भवति। सेनां नयति काचित् स्त्री चेदपि स्त्री प्रत्ययः न भवति। किमर्थम्, ईकारान्तं प्रातिपदिकं चेत् स्त्री प्रत्ययः कोऽपि न उक्तः। अस्तु, अग्रे उकारान्तस्य विषये एव बह्वादिः कश्चन गणः वर्तते, बह्वादिगणे ये शब्दाः वर्तन्ते तेभ्यः अपि ङीष् प्रत्ययः विकल्पेन भवति। बहुशब्दः उकारान्तः ङीष् प्रत्यये कृते अत्र प्रक्रियायां विशेषः कोऽपि नास्ति, उकारान्तश्चेत् यणसन्धिः भवति, बहु ई बह्वी। बह्व्यः नद्यः, भारते बह्व्यः नद्यः वर्तन्ते, अथवा भारते बहवः नद्यः वर्तन्ते, दोषो नास्ति। किमर्थं, स्त्री प्रत्ययः एव विकल्पेन अत्र,
बहवः नद्यः इति प्रयोगेपि दोषो नास्ति। बह्व्यः नद्यः इत्यपि प्रयोक्तुं शक्यते। अस्तु, एवं उकारान्त गुणवाचकपदं चेत् विकल्पेन ङीष् प्रत्ययः, बह्वादिगणे ये शब्दाः उक्ताः तेभ्यः विकल्पेन ङीष् प्रत्ययः। एवं उकारान्त मनुष्यजातिवाचकपदं चेत् तदापि तदा ऊङ् प्रत्ययः उक्तः। अयमपि कश्चन स्त्री प्रत्ययः। संहत्य स्त्री प्रत्ययाः तत्र टाप् डाप् चाप् त्रयः, ङीप् ङीष् ङीन् त्रयः षट्, ऊङ् इति एकः वर्तते, ति इति एकः अस्ति। एवञ्च अष्टौ स्त्री प्रत्ययाः भवन्ति। श्यङ् अन्यः कोऽपि अन्यः अपि अस्ति, किन्तु पूर्वम् अस्माभिः तत्र पठितं ष्फ इति अपि कश्चन स्त्री प्रत्ययः आसीत्, किन्तु ष्फ प्रत्ययान्तश्चेदपि पुनः तत्र ङीष् प्रत्ययः भवत्येव। अतः तत् वयं त्यजामश्चेदपि अष्टौ स्त्री प्रत्ययाः भवन्ति। एवं श्यङ् इत्यपि अस्ति, तत्रापि अन्यः कश्चन प्रत्ययः क्रियते। अतः प्रधानाः अष्टौ इति स्वीकर्तुं शक्यते। टाप् डाप् चाप्, ङीप् ङीष् ङीन्, ऊङ् ति। अत्र मनुष्यजातिवाचकम् उदन्तं प्रातिपदिकं चेत् तदा ऊङ् प्रत्ययः भवति। कुरुः, तत्र कुरोः अपत्यं स्त्री इति अर्थः भवेत्। अत्र इतोपि कानिचन सूत्राणि सन्ति, तत् भवन्तः प्रायः वार्तिकमस्ति। श्वश्रूः इत्यत्र वार्तिकं वर्तते। श्वश्रु शब्दः उकारान्तः, वार्तिकेन ऊङ् प्रत्ययः श्वश्रूः। एवं कुरुक्षेत्रस्य राजा कुरुः, तस्य अपत्यं स्त्री कुरुः। अतः कुरुदेशस्य राज्ञः पुत्री कुरुः इति भवति। एवमेव अन्यदेकमस्ति, सूत्रमेव अस्ति तदर्थमपि, पङ्गुशब्दः। पङ्गुशब्दात् स्त्रीत्वविवक्षायां पङ्गुः। अत्र पङ्गोश्च इति सूत्रमेव अस्ति, अतः ऊङ्। हा, किमर्थं विसर्गः आगच्छति कुरुः इति? कुरु इति न सिद्ध्यति वा? विसर्गस्य लोपः किमर्थं भवति? स्त्री प्रत्यय उपयोगितः किल। तत्र आकारान्तः अथवा ईकारान्तश्चेदेव लोपः। स्त्री प्रत्यय एवञ्च टाप् डाप् च एते प्रत्ययाः, अथवा ङीप् ङीष् ङीन् एते प्रत्ययाः सन्ति चेदेव सुप्रत्ययस्य लोपः भवति। तद् हल्ङ्याभ्यो वा तत्र? सत्यं सत्यं, ञाभ्यः। हा, ऊङ् इति ङकारः वर्तते किल। ङकारः अस्ति चेत् ङीयाप् न न न न, ञाप् नाम ङी। ओके, ङित् इति न उक्तं, ङी इति उक्तं। ङी इत्यनेन केवलं ङीप् ङीष् ङीन् त्रयाणां सामान्यः कर्मः ङी इति, ङित्वम्। ओके। अतः एवमेव युवति शब्दः ति प्रत्ययः, तत्रापि युवतिः इत्येव, सुप्रत्ययस्य लोपः नास्ति, केवलं। हा, तर्हि गुरुः इति अस्ति चेत् गुरुः इति भवति वा? किमर्थं? मनुष्यजाति इति स्वीकृतं वा तत्र? न, तत्र जातिवाचकं न तत्, अतः गुरुः इत्येव। जातिवाचकं नाम अधिकं तु जातेः लक्षणमस्ति अत्र। गुरुः इति प्रायः इदं क्रियापदं, क्रियाबोधकं, व्युत्पत्तिः का अस्ति अस्य? यतः मनुष्यः इति जातिवाचकं पदं भवति, गुरुः इति तु तादृशं पदं नास्ति। एकं क्रियाबोधकं पदं, यथा पाचकः इत्यादि पदानि वर्तन्ते। यः पचति सः पाचकः, यः आचार्यः, इदमपि जातिवाचकं पदम् इति न स्वीक्रियते। गुरु इत्यपि किं व्युत्पत्तिः का अस्ति अस्य?
तत्र उपदेशं करोति इत्यर्थे हा। तत्र क्रियाबोधकं पदं भवति इदं। तर्हि गुणवाचकात् गुर्वी अपि च गुरुः इति विकल्पेन वा? न न न न गुरुवी इति अस्ति खलु, गुरुवी इति तत्र गुणवाचकं भवितुमर्हति। गुरु इति गुणवाचकत्वेनापि प्रयुज्यते, तदा ओके, ओके। विकल्पः स्यात्, किन्तु गुरुः इति आचार्यः इति अर्थे पदमस्ति। हा। तत्र गुणवाचकमपि न जातिवाचकमपि न, तस्मात् गुरुः एव तिष्ठति वा? तत्र गुरुः इत्येव तिष्ठति। गुरुः इति शब्दः अस्ति, तत्तु गुणवाचकगुरुशब्दम् आश्रित्य। हा हा हा, एवम्। अस्तु, ततः ऊकारान्तं किमपि अस्ति चेत् किमस्ति? ऊकारान्तं प्रातिपदिकम् एकं तु ऊकारान्तं स्त्रीप्रत्यययोजनेन भवति। इदानीं यथा दृष्टं पङ्गुः, श्वश्रूः, अत्र तु स्त्रीप्रत्ययः एव वर्तते, अतः ऊकारान्तं। स्त्रीप्रत्ययेन विना ऊकारान्तम् अग्निभूः। अग्निभूः, अत्र धातुः एव अस्ति ऊकारान्तः, तत्र स्त्रीप्रत्ययः अयमेव इदं स्वभूः स्वयं भवति, एतादृशेषु यत्र धातुः एव वर्तते तत्र स्त्रीप्रत्ययः कोऽपि न भवति। स्त्रीत्वविवक्षायामपि स्त्रीप्रत्ययः नास्ति। किमर्थं? सूत्रं किमपि नास्ति तद्विषये, ऊदन्तप्रातिपदिकविषये। अस्तु, अग्रे ऋकारान्त, ह्रस्व ऋकारान्तं प्रातिपदिकं, ह्रस्वर्कारान्तं प्रातिपदिकं, तत्र ङि प्रत्ययः विहितः। उदाहरणार्थं कर्तृशब्दः, कर्ता पुल्लिङ्गे, स्त्रीलिङ्गे कर्त्री, कर्तृ इत्यस्मात् ङि प्रत्ययः। ङि प्रत्यये कृते सन्धिः, यण् सन्धिः भवति, कर्त्री। एवं वक्तृ वक्त्री, ऋकारान्तं प्रातिपदिकं चेत् तदा ङीप्। किन्तु मातृशब्दः ऋकारान्तः एव, किन्तु माता मात्री इति न भवति, तत्र निषेधः वर्तते। न षट्स्वस्रादिभ्यः, षट्संज्ञकेभ्यः पुनः स्वस्रादिभ्यः। स्वस्रादिः कश्चन गणः अस्ति, तेभ्यः ङि प्रत्ययः नास्ति। स्वसा, स्वसृशब्दः ऋकारान्तः, किन्तु स्त्रीलिङ्गे ङि प्रत्ययः नास्ति, स्वसा स्वसारौ इत्येव। एवं स्वस्रादिगणे मातृशब्दः अपि वर्तते, ननन्दा इत्येवं केचन शब्दाः वर्तन्ते तत्र। तस्मिन् गणे ये पठिताः तेभ्यः ङीप् नास्ति। प्रायः तस्मिन् गणे विद्यमानाः सर्वेपि औणादिकाः, उणादिप्रत्ययेन सिद्धाः। अतः कृत् प्रत्ययेन ये सिद्ध्यन्ति, कर्तृ वक्तृ श्रोतृ इत्यादि शब्दाः ये सन्ति, तेभ्यः स्त्रीत्वविवक्षायां ङीप् भवत्येव। गुरुवर्य, हाँ, ना नरौ नरः इति यद् नृ प्रातिपदिकम् अस्ति, तस्य किं भवति? तस्य नारी इति रूपं भवेत् तस्यैव। नारी किमपि कुत्रापि अस्ति खलु विषये, नरः नरौ नराः, तस्यापि नारी, अपि च एतस्य एकनिमेषम्, एवम् अस्यापि भवेद्वा इति। स्वस्रादिगणे के शब्दाः सन्ति एकवारं पश्यामः। शब्दः न भवेत् स्वस्रादिगणे। स्वसा
तिसृचतस्रश्च ननन्दा दुहिता तथा याता मातेति सप्तैते स्वस्रादय उदाहृता। एते सप्त शब्दाः स्वस्रादिगणे विद्यमानाः। तिसृ चतस्र स्वस्र ननन्द्र दुहितृ दुहिता पुत्री याता माता एते स्वस्रादयः। एवञ्च नृशब्दः अत्र नास्ति। अतः स्य एवम् अत्र अस्ति। सत्यं द्वयोः अपि नरयोः वृद्धिश्च इति गणसूत्रमस्ति। अतः नृशब्दः नरशब्दः उभयोः अपि नारी इत्येव रूपम्। गणसूत्रं कुत्र लभ्यते? इदं तु तत्र नरशब्दः शार्ङ्गरवादिगणे वर्तते। शार्ङ्गरवादि यञः नीन् इति सूत्रमस्ति। शार्ङ्गरवादिगणे विद्यमानं गणसूत्रमिदम्। 4173 अस्ति महोदय। शार्ङ्गरवाद्ययो नीन् इति सूत्रमस्ति। ऋतो इति अन्यत् सूत्रमपि दत्तमस्ति 4449। तस्य गणस्य अन्तः विद्यमानं सूत्रं नृनरयोर्वृद्धिश्च इति। एवं धन्यवादः। कल्पद्रुमे अस्ति महोदय, विवरणं शब्दकल्पद्रुमे अस्ति सम्यक्। अस्तु, एवञ्च तदपि अत्र योजयितुं शक्यते, प्रसिद्धमस्ति। अत्र नीन् प्रत्ययः शार्ङ्गरवादिगणे वर्तते। शार्ङ्गरवादि अस्तु योजयामः। अग्रे एजन्तं प्रातिपदिकं चेत् स्त्री प्रत्ययः नास्ति। गौः गोशब्दः, अत्र स्त्री प्रत्ययः कोऽपि नास्ति। रै शब्दः स्त्री प्रत्ययः अस्ति। गौः इति स्त्रीलिङ्गेऽपि गौः पुल्लिङ्गेऽपि गौः इत्येव, अत्र स्त्री प्रत्ययः न भवति। इत्येवम् अजन्तप्रातिपदिकानां विषये विचारः। ततः हलन्तं प्रातिपदिकं चेत्, नकारान्तं प्रातिपदिकं चेत् अत्र कानिचन सूत्राणि वर्तन्ते। विशेषेण नकारान्तं चेत् सामान्यतः नी प्रत्ययः भवति। दण्डः अस्याः अस्ति इति दण्डिनी, योगः अस्याः अस्ति इति योगिनी, पुल्लिङ्गे योगी, स्त्रीलिङ्गे योगिनी, दण्डिनी। एतादृशेषु नकारान्तं प्रातिपदिकं चेत् तदा स्त्री प्रत्ययः ङीप्। किन्तु नकारान्त संख्यावाचकं पदं चेत् तदा ङीप् न भवति। पञ्च स्त्रियः वर्तन्ते, पञ्चन् इति नकारान्तं प्रातिपदिकं, किन्तु तत्र ङीप् प्रत्ययः नास्ति। तत्र षट्संज्ञकेभ्यः स्वस्रादिभ्यः, स्वस्रादिविषये पूर्वम् इदानीमेव उक्तम्। एवं संख्यावाचकानामपि स्त्री प्रत्ययः निषिद्धः वर्तते, अतः स्त्री प्रत्ययः न भवति। सप्त महिलाः, सप्तन् इति प्रातिपदिकं। दश बालिकाः, दशन् इति प्रातिपदिकं, कुत्रापि स्त्री प्रत्ययः न भवति। एवम् अन्नन्तं प्रातिपदिकं चेत् अन्ते अन् इति भवेत्। बहुव्रीहि समासः वर्तते चेत् पुनः उपधालोपः, उपधायाः लोपः अपि यदि अस्ति तर्हि ङीप् प्रत्ययः भवति, डाप् प्रत्ययः भवति, उभयोः अभावः। विकल्पेन ङीप् डाप् तद्रहितं रूपत्रयं भवितुमर्हति। उदाहरणार्थं बहुराजन् इति अन्नन्तं प्रातिपदिकं। बहवः राजानः यस्याः नगर्याः स्यात्, तस्याश्चित् नगर्याः, तदा किं भवति? अन्नन्तं प्रातिपदिकम् इति कारणेन पुनः अन् अकारस्य लोपः भवति। राजन् शब्देपि अकारस्य लोपः वर्तते, राज्ञः राज्ञा इत्यादौ। एवम् अत्रापि लोपः भवति। एवञ्च अतः बहुराज्ञी ङी प्रत्यये, बहुराजा डा प्रत्यये, बहुराजा इति पुनः लिखितम्, उभयोः डा प्रत्ययस्य ङी प्रत्ययस्य अभावे। अत्र रूपभेदः एकवचने न ज्ञायते, द्विवचने रूपभेदः ज्ञायते। उदाहरणार्थं बहु इति डा प्रत्ययश्चेत् बहुराजा बहुराजे बहुराजाः, रमारमे रमाः इत्येवं रूपाणि। यदि
डा प्रत्ययोपि नास्ति तर्हि बहुराजा बहुराजानो बहुराजानः नकारान्तवत् रूपाणि अतः अत्र रूपत्रयं भवितुमर्हति अन्नन्त बहुव्रीहि समासश्चेत् अस्तु इदं नकारान्तस्य विषये ततः उगिदन्तं चेत् उक् इत यस्य तादृशः प्रत्ययः चेत् उदाहरणार्थं शतृ प्रत्ययः अस्ति शतृ प्रत्यये ऋकारस्य इत्संज्ञा अतः ऋकारः उक् प्रत्याहारे अन्तर्भवति अ इ उन् ऋ लक् उ ऋ ल एते उक् प्रत्याहारे अन्तर्भवन्ति उक् इति यस्य सः उगित् उगित् प्रत्ययः चेत् तदा स्त्रीत्वविवक्षायां ङीप् उदाहरणार्थं भवत् भवत् शब्दः डवत् प्रत्ययान्तः उणादिः डवतु उकारस्य इत्संज्ञा अस्ति अतः स्त्रीलिङ्गे भवति भवत्याः नाम इत्यादौ एवं पचन्ति शतृप्रत्ययान्तः शतृप्रत्यये ऋकारस्य इत्संज्ञा अस्ति अतः उगित् उगिदन्तत्वात् ङीप् गुणवती मतु प्रत्ययः मतु प्रत्यये उकारस्य इत्संज्ञा अस्ति अतः गुणवत् इति उगिदन्तं प्रातिपदिकं भवति तस्मात् स्त्रीत्वविवक्षायां ङीप् गुणवती श्रीमती प्रसिद्धं मतु प्रत्ययः अतः एव ङीप् श्रीमती श्रीः अस्याः अस्ति इति श्रीमती भगवती अस्तु उगिदन्तात् प्रातिपदिकात् ङीप् भवति उगित् उक् इत् यस्य अस्तु अग्रे अन्ये केचन हलन्ताः हलन्तानां विषये उक्तमस्ति उदाहरणार्थं पादशब्दः तत्र पादशब्दः यदा पाद् इति रूपं प्राप्नोति कदा पाद् इति रूपं प्राप्नोति इति चेत् बहुव्रीहि समासश्चेत् बहुव्रीहि समासे तत्र अकारस्य लोपः भवति अतः पाद् इति रूपं प्राप्नोति यदा पाद् इति रूपं वर्तते अर्थात् बहुव्रीहि समासः यदा वर्तते तदा ङीप् विकल्पेन द्विपदी द्वौ पादौ यस्याः सा द्विपदी अथवा द्विपाद् तत्र पद् इति आदेशः कृतः ङीप् प्रत्यये परे अतः द्विपदी ङीप् प्रत्ययः नास्ति चेत् पद आदेशोऽपि नास्ति द्विपाद् किन्तु तद्विषये अन्यः कश्चन विशेषः वर्तते ऋचिवाच्यायां ऋक् ऋग्वेदस्य मन्त्रः ऋक् इष्टा चेत् तदा किं भवति टाप् प्रत्ययः भवति द्वौ पादौ यस्याः ऋचः सा ऋक् द्विपदा ऋक् अत्र ङीप् नास्ति इति पादशब्दविषये वस्तुतः पादशब्दः प्रायः इदं पूर्वमेव योजयितुं शक्येत यतः वस्तुतः अयं हलन्तो न अकारान्तः उपरि एव योजयिष्यामि एवञ्च अत्रापि बहुव्रीहि समासश्चेत् ङीप् विकल्पेन ऋचिवाच्यायां टाप् भवति अन्ते युवन् शब्दः युवन् शब्दात् स्त्रीत्वविवक्षायां प्रायः इदं नकारान्ते एव योजयितुं शक्यते पूर्वमेव नकारान्तः किन्तु स्त्रीत्वविवक्षायां तिप् प्रत्ययः भवति यूनः तिः एकस्य शब्दस्य प्रत्ययः उक्तः अतः युवतिः इति रूपम् अत्रापि सुप्रत्ययस्य लोपः नास्ति केवलं ज्ञाबन्तः ञन्तः आबन्तश्चेदेव प्रत्ययस्य लोपः अत्र युवन् नकारस्य लोपः भवति न लोपः प्रातिपदिकान्तस्य अतः युवतिः इति रूपम् एवं हलन्त प्रातिपदिकं चेत् तत्र विशेषेण किमपि न उक्तं स्त्रीत्वविवक्षायां वाच् स्त्रीलिङ्गे विद्यमानं वाक् इत्येव भवति तत्र स्त्रीप्रत्ययः कोऽपि नास्ति एवं कुजदेव स्त्रीप्रत्ययः उक्तः हलन्तेभ्यः अजन्तेषु विशेष आधिक्येन ह्रस्वाकारान्तशब्दात् बहवः स्त्रीप्रत्ययाः विहिताः वर्तन्ते इति अत्र सर्वं नास्ति
केचन विषयाः मया त्यक्ताः वर्तन्ते गुणवाचकानां विषये वर्तते गुणवाचक सत्यं पुनः वर्णवाचकशब्दानां विषये अपि उक्तं तत् मया त्यक्तं पुनः बहुव्रीहिसमासविषये अपि केचन विशेषसमासाः उक्ताः तेषां प्रयोगः अल्पः इति कारणेन मया त्यक्तमस्ति अन्यत् सर्वं प्रसिद्धमिदस्ति तत् सर्वम् अत्र योजितम् एवञ्च एतावत् स्तुतिप्रत्ययविषये सङ्ग्रहः प्रश्नः कोऽपि अस्ति वा इदं किं रमाशब्दः टाबन्तः सत्यं रमा एवं तत्र टाप् प्रत्ययः अस्ति एव रमा इत्यत्र अग्रे सप्तानाम् अह्नानां समाहारः सप्ताहः सप्ताहशब्दात् नी प्रत्ययः भवति वा नो चेत् सप्ताहः इति नित्यपुल्लिङ्गशब्दो वा एवं सप्ताहः इत्यत् न भवति किमर्थम् इति चेत् तत्र समासे लिङ्गनिर्णयार्थं केचन विषयाः सन्ति रात्राह्नाः पुंसि नवरात्र संख्यापूर्वं रात्रं क्लीबम् इति वर्तते अतः नवरात्रं नवानां रात्रीणां समाहारः नवरात्रं किन्तु अहन् शब्दः अस्ति चेत् पुल्लिङ्गे भवति अतः सप्ताहः अत्र ङीप् नास्ति पुनः स अहन् नकारान्तः शब्दः अकारान्तोऽपि न रात्रिशब्दः नवानां रात्रीणां रात्रि इति कारान्तः तत्र इदं सर्वं समासे समस्तपदस्य लिङ्गं किम् इति विषये समासप्रकरणे चर्चितमस्ति अतः अत्र न योजितम् ब्राह्मणस्य स्त्री ब्राह्मणी इति ङीष् सत्यं ब्राह्मणस्य स्त्री ब्राह्मणी इत्यत्र जातिवाचकं पदम् अतः ङीष् पुंयोगात् इति पदस्य अर्थः कः पुंयोगात् नाम पुंसः पुरुषस्य सम्बन्धेन स्त्रियां यदा पदं प्रयुज्यते तदेव उदाहरणम् अस्ति खलु अत्र गोपी या स्वयमेव गां पालयति सा गोपा भवति तत्तु स्वयं सा करोति इति कारणेन प्रयुक्तं पदम् कश्चन वर्तते गोपः सः गोपालकः तस्य भार्या गोपालकस्य भार्यायां गोपपदं पुरुषसम्बन्धेन अयं गोपालकः इति सम्बन्धेन स्त्रियां प्रयुज्यमानं पदम् एतादृशं पुंयोगात् स्त्रियां प्रयुज्यमानं पदं भवति तदा ङीष् प्रत्ययः भवति इति उक्तं गोपस्य स्त्री गोपी इति गोप स्वयं या गां पालयति सा तु गोपा अस्तु अतः पुंयोगात् पुंसः पुरुषस्य सम्बन्धेन स्त्रियां प्रयुज्यमानं पदं चेत् ङीष् कुलपतिशब्दस्य स्त्रीत्वं भवति वा भवितुम् अर्हति कुलपत्नी इति यदि काचित् स्त्री कुलस्य पतिः चेत् कुलपत्नी इति प्रयोगः शक्यते अस्तु अन्यः कोऽपि प्रश्नः आचार्य तर्हि राष्ट्रपतिः इत्यस्य भवति राष्ट्रपतिः राष्ट्रपत्नी यदा प्रतिभा पाटिल् आसीत् तदा राष्ट्रपत्नी इति प्रयोगः क्रियते दोषो नास्ति अस्तु किन्तु विकल्पेन अतः राष्ट्रपतिः इत्यपि प्रयोगे दोषो नास्ति चाप् डाप् इति केवलं स्वरभेदार्थं वा एवम् एवं तावदेव प्रक्रियायां कोऽपि भेदः नास्ति ङीप् ङीष् ङीन् एतेषामपि प्रक्रियायां भेदो नास्ति टाप् डाप् चाप् एतेषामपि प्रक्रियायां भेदो नास्ति स्वरभेदः